अथ ज्ञाननिष्पत्तिस्थलम् ज्ञानस्य व्यवहारेपि ज्ञानस्य व्यवहारेपि ने भावात् स्वभावतः स्वभावत भावात् स्वभावतः स्वप्नवज्ञाननिष्पत्या स्वप्नवज्ञाननिष्पत्त्या ज्ञाननिष्पन्न इत्यसौ ज्ञाननिष्पन्न इत्यसौ स्वप्नजातं यथा ज्ञा स्वप्नजातम् यथा ज्ञानम् सह स्वार्थैर्निवर्तते सह स्वार्थैर्निवर्तते तथात्मनि प्रकाशेतु तथात्मनि प्रकाशेतु ज्ञानं ज्ञेयं निवर्तते ज्ञानं ज्ञेयं निवर्तते परिपूर्णे महानन्दे परिपूर्णे महानन्दे परमाकाशलक्षणे परमाकाशलक्षणे शिवे विलीन चित्तस्य शिवे विलीन चित्तस्य कुतोग्ने न्तरे कथा भूतो ज्ञेयान्तरे कथा अखण्डानन्द संवृत्ति अखण्डानन्द संवृत्ति स्वरूपं ब्रह्म केवलम् स्वरूपं ब्रह्म केवलम् मिथ्या तदन्यदित्येष मिथ्या तदन्यदित्येषा स्थितिर्ज्ञानमि होच्यते स्थितिर्ज्ञानमि यद् सत्तात्मनानुवृत्तम् यद् घटादिषु परं हि तत् घटादिषु परं हि तत् व्यावर्तमानामिथ्येति व्यावर्तमानामिथ्येति स्थितिर्ज्ञानमिहोच्यते स्थितिर्ज्ञानमिहोच्यते अकारणमकार्यम् कार्यम् यत् अशेषोपाधि वर्जितम् अशेषोपाधिवर्जितम् तद्ब्रह्म तदहम् चेति तद्ब्रह्म तदहम् चेति निष्ठाज्ञानमुदीर्यते निष्ठाज्ञानमुदीर्यते नाताप्यहं ज्ञेयमिदम् नाताप्यहं ज्ञेयमिदम् इति व्यवहृतिः कुतः इति व्यवहृतिः कुतः अभेद ब्रह्मस्वारस्ये अभेद ब्रह्म स्वारस्ये, स्वारस्ये। निरस्ताखिलवस्तूनि निरस्ता इति नाननिष्पत्तिस्थलम्